हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 38तमं दिनम्। इदानीम् एकवारं वयं सर्वाणि उदाहरणानि एकवारं मेलयित्वा वयं पश्यामः। अत्र एतादृशं भवति। अत्र उपरि ये वर्णाः सन्ति ते वर्णाः परवर्णाः। चकारः चकारः छकारः जकारः झकारः ञकारः। तथा स्तुवर्णाः पूर्ववर्णः इत्युक्ते यत्र स्तुवर्णः ततः परं श्चुवर्णः भवति तत्र कथं कानि उदाहरणानि सन्ति इति अत्र द्रष्टुं शक्यते। यत्र सकारात् परं शकारः भवति कथं भवति तत्र किम् उदाहरणम्। अत्र रामश्चेते, अत्र रामश्चेते इति उदाहरणं। पुनः सकारात् परं चकारस्य उदाहरणं, तत्र रामः चरति रामश्चरति। पुनः सकारात् परं चकारस्य उदाहरणं रामश्छात्रः। पुनः तत्र सकारात् परं चकारस्य उदाहरणं तत्र मस्जति, पुनः मस्जति, पुनः मज्जति, तद्वयं दृष्टवन्तः। पुनः तत्र सकारात् परं तत्र यदि मृदु वर्णः भवति इत्युक्ते वर्गतृतीयः द्वितीयः तृतीयः चतुर्थः पञ्चमः यत्र भवति, यत्र जकारः झकारः ञकारः भवति, पदान्ते यत्र तादृशः सकारः भवति तस्य ऋत्वं भवति। प्रायशः वयं विसर्गसन्धिप्रकरणे वयं पठिष्यामः। अतः अत्र उदाहरणानि न भवन्ति, अत्र ऋत्वमेव भवति इति कारणे उदाहरणानि न भवन्ति। परन्तु अपदान्तस्थले एव अत्र एकम् उदाहरणं दृश्यते, तदेव मज्जति इति। परन्तु अत्रापि यदि पदान्तत्वं भवति तत्र पुनः ऋत्वमेव भवति। अतः जकार झकार ञकारयोः ञकाराणां तत्र ऋत्वं भवति। पुनः तकारस्य तकारशकारयोः तत्र कथं भवति उदाहरणं, तत्र संशम्भुः इति उदाहरणं। पुनः अत्र एकं स्मर्तव्यं, यत्र यत्र पदान्ते तकारः थकारः धकारः भवति चेत् झलां जशोन्ते इत्यनेन तत्र जष्ट्वं भवति। अतः तत्र स्तोः श्चुनाश्चुः इत्यस्य अवकाशः एव नैव भवति। परन्तु यत्र पदान्तत्वं नास्ति, पदस्य मध्ये कुत्रचित् अत्र योगः एतादृशयोगः भवति, तत्र स्तोः श्चुनाश्चुः इत्यस्य प्रसङ्गः भवति। तादृशानि उदाहरणानि एव इमानि। अत्र तकारशकारयोः अपदान्ते उदाहरणं संशम्भुः संशम्भुः तथा म्लेच्छनीया इति एतत् उदाहरणद्वयम् अपदान्ते भवति। परन्तु पदान्ते तु सर्वत्र जष्ट्वमेव भवति। अतः सर्वत्र पदान्ते तकारस्य थकारस्य धकारस्य च जष्ट्वं भवति। अतः तानि सर्वाणि पदानि अपि तत्र मृदुव्यञ्जनयुक्तानि एव भवन्ति तेषाम् अन्ते। अतः तत्र अवश्यं तत्र दकारः एव भवति। तकारस्य दकारः, थकारस्य दकारः, धकारस्य दकारः। अतः अत्र दकारस्य एव उदाहरणानि दृश्यन्ते। अतः अत्र कथम् उदाहरणं किम् अस्ति, दकारशकारयोः तच्छेते इति उदाहरणं, दकारचकारयोः तच्चलति, दकारच्छकारयोः तच्छात्रः, दकारजकारयोः तज्जगाम, पुनः दकारझकारयोः दज्झर्झरिति झर्जति, पुनः दकारञकारयोः त्यञकारः एवम् उदाहरणानि तत्र दृश्यन्ते। पुनः इदानीम् अन्ते नकारः एव अवशिष्यते। पुनः नकारस्य साक्षात् तत्र ञकारादेशः भवति, तेन विद्वान् शेते इति रूपम्। अत्रापि चकारछकारयोः पुनः तत्र ऋत्वं भवति, वयम् अग्रे पश्यामः। नकारस्य ऋत्वम् अग्रे भविष्यति पदान्ते। पुनः अत्र जकारस्य उदाहरणं, नकारजकारयोः विद्वान् जगाम इति उदाहरणं। नकारझकारस्य नकारझकारयोः उदाहरणं तत्र विद्वान् झर्जति। पुनः नकारणकारयोः उदाहरणं विद्वाञकारः इति उदाहरणं। प्रायशः यत्र अनुनासिकसन्धिः भवति तत्र विकल्पेन अन्यदपि रूपं भवितुम् अर्हति, परन्तु तत्र तदहम् अत्र न लिखितवान्। प्रायशः यदि पूर्वतनपृष्ठे प्रक्रियां पश्यति चेत् तत्र ज्ञायते, परन्तु अत्र विकल्पं विना, वैकल्पिकनियमं विना तत्र साक्षात् यद्रूपं भवति तदेव अत्र लिखितम् अस्ति।
अस्तु, एतावत्पर्यन्तं स्तु वर्णात् परं स्चु वर्णः भवति चेत् कथं भवति इति दृष्टम्। इदानीं तत् विपरीतं पश्यामः। यत्र स्चु वर्णः प्रथमं भवति ततः परं यत्र स्तु वर्णः भवति तत्र कथं भवति कार्यम् इति वयं पश्यामः। तत्र शकारं स्वीकुर्मः चेत् शकारसकारयोः उदाहरणानि न दृश्यन्ते। ततः परं शकारात् परं यदि तवर्गः भवति चेत् तत्र शात् इति एकं निषेधसूत्रमस्ति। अत्र शात् इति एकं सूत्रं, तद् शुत्वस्य निषेधसूत्रं भवति। तत् सूत्रम् अत्रैव तस्य कार्यं भवति। यत्र शकारः तस्मात् परं यत्र तवर्गः भवति तत्र शात् इत्यनेन तत्र शुत्वस्य निषेधः भवति। अन्यत्र पश्यामः, अन्यत्र चवर्गीयवर्णः यदा सकारात् पूर्वम् अथवा तकार धकार दकार धकाराणां धकारेभ्यः पूर्वं यत्र भवति तत्र कुत्वकार्यं भवति। तत्र प्रायशः चोः कुः इति अस्माभिः पूर्वमेव दृष्टं, परन्तु अस्माकं लघुसिद्धान्तपाठ्यक्रमे नास्ति। प्रायः अग्रे अस्ति, परन्तु सन्धिप्रकरणे कुत्वकार्यं नास्ति, अतः अस्य अध्ययनं न भवति। परन्तु तत्र कुत्वं भवति इति कारणेन तत्र चकार छकार जकार झकार ञकाराः न तिष्ठन्ति, तथैव प्रकृत्या न तिष्ठन्ति, अतः तस्य कवर्गादेशः भवति। अतः तत्र कार्यं नास्ति अस्य सूत्रस्य। तथा अग्रे पश्यामः चेत् एतद् उदाहरणम् अस्माभिः दृष्टं। चकारात् परं नकारः, तत्र याच्ञा इति एकम् उदाहरणं। पुनः अत्र मध्ये चकार नकारयोः पुनः कुत्वं भवति। अत्र एकं स्मर्तव्यम्, अत्र कुत्वं कुत्वम् एतत्तु पदान्ते एव भवति, अतः अपदान्ते उदाहरणानि एतानि भवन्ति। अत्र याच्ञा तथा यज्ञः इमे द्वे उदाहरणे अपि अपदान्ते उदाहरणानि सन्ति। परन्तु तत्र यदि पदान्ते कुत्रचित् इयं स्थितिः भवति, चकार नकारयोः योगः यदि भवति, तदानीं तत्रापि कुत्वमेव भवति। अतः सर्वत्र कुत्वमेव, अत्र अपदान्तस्य उदाहरणानि कानिचन भवितुम् अर्हन्ति एतादृशानि। अस्तु, एतावता तत्र स्तोः श्चुनाश्चुः अस्य अध्ययनं समाप्यते। अत्र प्रश्नः अस्ति वा? हरि ओम् महोदय। हरि ओम्। यज् अधिकं न वा महोदय अपदान्ते? यज् इति तत्र दृष्टं खलु, अत्र यज् ततः परं ञकार, अपदमेव। अत्र नः इति प्रत्ययः। अस्तु महोदय, धन्यवादः। अनन्तरम् अत्र लघुसूचना, अत्र बहुभिः अत्र एतादृशम् उच्यते। याच् अधिकं ञा, यज् अधिकं ञः, अथवा याच् योगः ञा, यज् योगः ञः, तादृश अपशब्दप्रयोगः मा क्रियताम्। अत्र योगः अधिकः तत्र वाक्ये न युज्यते, कृपया तथा मा पृच्छन्तु। प्लस् एव उपयोगं कुर्वन्तु। तत्र याच् प्लस् ञा, यज् प्लस् ञः इत्येव वक्तुं शक्नुवन्ति। तत्र योगः अधिकः एतादृशशब्दाः तत्र वाक्ये सम्यक् न युज्यन्ते। अत्र वस्तुतः तत्र व्याकरणदोषः एव वस्तुतः तत्र अस्ति। किमर्थं तथा कुर्मः? तत्र प्लस् इत्यस्य साक्षात् सुष्ठु संस्कृतेन वयं वदामः इति प्रयत्नेन प्लस् इत्यस्य योगः अधिकः इति शब्दं प्रयुज्य अपसंस्कृतं वयं वदामः। तथा मा कुर्वन्तु कृपया। अस्मिन् स्तरे न तथा मा कुर्वन्तु। यदि तथा पूर्वं कोविदस्तरे वा कुत्रचित् अन्यत्र तथा अभ्यासः कृतः चेत् चिन्ता नास्ति, परन्तु अस्मिन् स्तरे इतः परं तथा मा कुर्वन्तु। अद्यतनसङ्क्षेपः। अद्य वयं स्तोः श्चुनाश्चुः एतत् श्चुत्वविधायकं सूत्रं वयं दृष्टवन्तः। तानि सर्वाणि अपि उदाहरणानि अस्माभिः दृष्टानि। अग्रिमकक्षायां वयं श्टुनाष्टुः तथा नापदाण्टाटोरणा तोः शिः शि शात् एतानि सूत्राणि पठिष्यामः। तथा लघुपरीक्षायाः प्रश्नोत्तरमपि परिशीलितवन्तः। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।